हरि ओम श्री राधाकृष्णाभ्यां नमः। श्रीमद्भागवत महापुराणम्। हरि ओम त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। श्रीमद्भागवत पाठ विधिः। स्नातशुचिर्भूत्वा प्राणायानम्य त्रिराचम्य च मङ्गलपाठपूर्वकं भागवन्तं प्रणमेत्। तदनुसञ्चिते षोडशोपचारैर्मानसोपचारैर्वाभ्यासं सुखं वासुदेवं श्रीमद्भागवतग्रन्थं च सादरं सविनयं सभक्तिभावं सम्पूजयेत्। ततः पाठारम्भात् प्राक् ॐ नमो भगवते वासुदेवाय इति द्वादशाक्षरमन्त्रम् ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इति गोपालमन्त्रं अष्टोत्तरशतं जपेत्। पश्चादेवं विनियोजितः विनियोगः। ओमस्य श्रीमद्भागवतख्यस्तोत्रमन्त्रस्य नारद ऋषिः बृहति छन्दः। श्रीकृष्ण परमात्मा देवता ब्रह्मबीजं भक्तिशक्तिः ज्ञानवैराग्यकीलकं मम श्रीमद्भागवत प्रसादसिद्ध्यर्थं पाठे विनियोगः। ऋष्यादिन्यासः। नारदर्षये नमः। शिरसि बृहति छन्दसे नमः। मुखे श्रीकृष्ण परमात्मा देवतायै नमः। हृदि ब्रह्मबीजाय नमः। गुह्ये भक्तिशक्तये नमः। पादयो ज्ञानवैराग्यकीलकाय नमः। नाभौ श्रीमद्भगवत प्रसादसिद्ध्यर्थक पाठविनियोगाय नमः। सर्वाङ्गे द्वादशाक्षरमन्त्रेण हृदयाद्यङ्गन्यासं करन्यासं च कुर्यात् अथवा दोङ्कितरीत्याङ्गन्यासकरन्यासौ विदध्यात् अङ्गन्यासः। ॐ क्लां हृदयाय नमः। ॐ क्लीं शिरसि स्वाहा। ॐ क्लूं शिखायै वसट। ॐ क्लीं कवचाय हुम्। ॐ क्लौं नेत्रत्रयाय वसट। ॐ क्ल अस्त्राय फट् करन्यासः। ॐ क्लां अङ्गुष्ठाभ्यां नमः। ॐ क्लीं तर्जनीभ्यां नमः। ॐ क्लूं मध्यमाभ्यां नमः। ॐ क्लीं अनामिकाभ्यां नमः। ॐ क्लीं कनिष्ठिकाभ्यां नमः। ॐ क्ल करतलकरपृष्ठाभ्यां नमः। तद्ध्यानम् कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि अस्ति स्वस्तरुणिकराग्रविगलत्कल्पप्रसूनां प्लुतं वस्तु प्रस्तुतवेणुनादलहरिनिर्वाणनिर्व्याकुलं स्रस्तस्रस्तनिवाद्धनिवैविलसद्गोपीसहस्रावृतं हस्तान्यस्तनतापवर्गमखिलोदारं किशोराकृति। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यं। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे वृथासुतम्। अथ प्रथमोऽध्याय। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयनिविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतकपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरभुविने दुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषेषु तमासीनमभिवाद्य महामतिं कथामृतरसास्वादकुशलशौनको ब्रवीत्। शौनक उवाच। अज्ञानध्वान्तविध्वंसकोटिसूर्यसमप्रभ सुताख्याहि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिराशश्च विष्णवे क्रियते कथं। ह्य घोरे कलौ प्रायो जीवश्च सुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणं। श्रेयसां यद्भवेत् श्रेयपावनानां च यत्पावनम्। कृष्णप्राप्तिकरं शाश्वतसाधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुस्वर्ग
सम्पदं प्रयच्छति गुरो प्रीतो वैकुण्ठं योगी दुर्लभं सुत उवाच प्रीतिशौनकचित्ते ते यतो वाच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्तियोगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु कालव्यालमुखग्रास त्रास निर्णास हेतवे श्रीमद्भागवतं शास्त्रं कलौ किरेण भाषितम् एतस्मादपरं किञ्चिन्मनशुद्धेन विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् दर्क्षिते कथं वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन् सुखं नत्वा वदन् सर्वे स्वकार्यकुशला पुरा कथासुधां प्रयच्छ स्वं गृहीत्वैव सुधामिमम् एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतं क्व सुधा क्व कथा लोके क्व काच क्व मणिर्महान् भ्रमरातो विचार्यैवं तददेवाञ्जहासः अभक्तांस्तांश्च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवते वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षं तथा वीक्षा पुरा दातापि विस्मिता सत्यलोके तुलं बद्ध्वा तोलयत् साधनान्यज लघुन्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनात् श्रवणात् साद्य वैकुण्ठफलदायकं सप्ताहेन श्रुतं चेतत् सर्वथा मुक्तिदायकं सनकादि पुरा प्रोक्तं नारदाय दयापरे यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणा सप्ताहश्रवणविधि कुमारैस्तस्य भाषिता शौनक उवाच लोकविग्रहमोक्तस्य नारदस्य स्थिरस्य च विधिश्रावे कुतः प्रीतिसंयोग कुत्र तैः सह सुत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत्प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वार ऋषयो मला सत्सङ्गार्थं समायात ददृशुस्तत्र नारदं कुमार ऊचु कथं ब्रह्मन्दिना मुख कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचेतोऽसि गतवित्तो यथा जन तवेदं मुक्तसङ्गस्य नो चेतं वद कारणं नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः न पश्यं कुत्रचिच्छर्म मनस्सन्तोषकारकं कलिना धर्ममित्रेण धारेयं वधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं वरिणो जीवा वराकाकुटभाषिणा मन्दसुमन्दमताय मन्दभाग्यायुपद्रुता पाखण्डनिरता सन्तो विरक्ता सपरिग्रहा तरुणी प्रभुता गेहेश्यलको बुद्धिदायक कन्या विक्रयिणो लोभा दम्पतीनां चक्तकल्कनम् आश्रमायावनैरुद्धास्तीर्थानि सरितास्तथा देवता यतनान्यत्र दुष्टैर्निष्ठानि भूरिशा न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नर कलिदा वा नलेनाद्य साधनं वस्मतां गतम् अट्टशूलं जनपदा शिवशूलादिजातय कामिन्या केशशूलिन्या सम्भवन्ति कलाभिः एवं पश्यन् कलेर्दोषान् पर्यटन् नवनीमहं यमुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतं तन्मुनीश्वर एका तु तरुणी तत्र निषण्णा खिन्नमानसा वृद्धौ पतितौ पार्श्वे निःश्वसन्ता वचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयो पुरा दशदिक्षु निरीक्षन्ति रक्षितारं निजं वपु विद्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूराद् गतः सोऽहं कौतुकेन तदन्तिकं मा दृष्ट्वा चोत्थिता बाला विबला च ब्रवीद्वच बालोवाच भो भो साधु क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच
काशी त्वं काव्यमौचेमा नार्यका पद्मलोचना वददेवी सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्या सरितश्चेमा मत्सेवार्थं समागता तथापि न च मे श्रेयसेविताया सुरैरपि इदानीं शृणु मद्वार्तां सचित्तस्त्वं तपोधन वार्तामेपि तथापि अस्ति तां श्रुता सुखमावह उत्पन्ना द्रविडेशाहं वृद्धिं कर्णाटके गता क्वचिन् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलेर्योगात् पाखण्डै खण्डिताङ्गका दुर्बलाहं चिरं याता पुत्राभ्यां समन्दताम् वृन्दावनं पुनः प्राप्य नवीनेव सुरूपिणे जातां युवती सम्यक् पृष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतौ मे क्लिश्यतग्रश्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् श्रुतौ वृद्धा भीमौ कुता त्रयाणां सहचारित्वात् परित्यं कुतः स्थितं घटते जरठा माता तरुणौ तनयाविति अत शोचामि चात्मानं विस्मयाभीष्टमानसा वद योगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे न विषादस्त्वया कार्यो हरिशं ते करिष्यति सुत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमुचे मुनीश्वर नारद उवाच शृणुष्वा वहिता बाले योगोऽयं दारुणः कलि तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जनागासुरायन्ते साठ्य दुष्कर्मकारिण यः सन्तो विषीदन्ति प्ररिष्यन्ति यः साधव धत्ते धीरं तु यधीमान् सधीरा पण्डितोऽथवा अस्पृश्यान्नवलोक्येयं शेषभारकरीधर वर्षे वर्षे क्रमात् जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणेन वा धन्यं वृन्दावनं तेन भक्तिर्नित्यति यत्र च अत्रिमौ ग्राहका भावान् न जरामपि मुञ्चता किञ्चिदात्मसुखे नेह प्रसुप्तिर्मन्यते न यो भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो यशुचि कलि प्रवृत्ते तु कलौ सर्वसारकृत् कुत्र गतो महान् करुणापरेण हरिणाप्यधर्म कथमीक्षते ममे संशयं छिन्दि त्वद्वाचा सुखितास्म्यहं नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मालं ते गमिष्यति यदा मुकुन्दो भगवान् मां त्वयक्त्वा स्वपदं गत तद्दिनात् कलिरायात सर्वसाधनबाधक दृष्टो दिग्विजये राज्ञा दिनवत्सरणं गत न मया मरणीयोऽयं सारङ्ग इव सारभोक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनिरसं विष्णुरातः स्थापितवान् कलिजानं सुखाय च कुकर्माचरणात् सार सर्वतो निर्गतो धुना पदार्था संस्थिता भूमौ बीजहीनास्तु सा यथा भृभृर्भगवते वार्ता गे गेहे जने जने कारिता गणलोभेन कथसारस्ततो गत अत्युग्रभूरिकर्मणो नास्तिकारौरभाजना तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गत कामक्रोध महालोभ तृष्णाव्याकुलचेतस तेऽपि तिष्ठन्ति तापसि तापसारस्ततो गत मनसश्चाजला जयाल्लोभादम्भ पाखण्ड संश्रय शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्य उत्पादने दक्ष अदक्ष मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदाय पुरःसर एवं प्रलयतां प्राप्तो वस्तुसारस्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दोषणम् अतस्तु पुण्डरीकाक्ष स ते निकटे स्थिता सुत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूया श्रूयतां तच्च शौनक भक्तिरुवाच सुरार्षे त्वमि धन्योऽसि मद्भाग्येन समागत साधूनां दर्शनं लोके सर्वसिद्धिकरं परं
जयति जगति मायं यशकायादवास्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। हरिं तत्सत् श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमात्म्ये भक्तिनारदसमागमो नाम प्रथमोत्तम। श्रीकृष्ण गोविन्द हरे मुरारी हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।